श्री स्वयं श्रीकटनेषु भवनेश लक्ष्मी पापात्मनां कृतिधियां हृदयेश बुद्धि सरदा शतां कुलजन् प्रव्रस्य लज्जा त्वां तां नता सब परिपालय या देवी विश्वम्। ॐ भूर्भुवः स्वः षोडशमातृकायेभ्यो नमो नमः। ध्यानं समर्पयामि। ॐ वशो पवित्रमति मंत्रस्य प्रजापति ऋषि सविता जगति छन्दो वस्या वाहने पूजने विनियोगः। ॐ वशो पवित्रमासि सहस्रं वशो पवित्रमासि सहस्रधारं देवता समिति पुनातु वशो पवित्रेणम्। ॐ ध्रुवाय नमो ध्रुवाये आवयामि स्थापयामि पूजयामि। ॐ धराय नमो धरा आवयामि स्थापयामि पूजयामि। ॐ सोमाय नमो सोमा आवयामि स्थापयामि पूजयामि। ॐ आपाय नमो आपा आवयामि स्थापयामि पूजयामि। ॐ अनिलाय नमो अनिलाय आवयामि स्थापयामि पूजयामि। ॐ प्रतिषाय नमो प्रतिषाय आवयामि स्थापयामि पूजयामि। ॐ प्रभासाय नमो प्रभासाय आवयामि स्थापयामि पूजयामि। ॐ अश्वस्वेभ्यो नमो भ्यो नमो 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 आवयामि स्थापयामि पूजयामि। अश्वस्वेभ्यो नमो नमो। एतानि धूप दीप गंध अक्ष मंत्र पुष्पांजलिं सदक्षिणां समर्पयामि। दिव्य वस्त्र दिव्य देह।